जय श्रीमन्नारायण। उत्तर अमेरिकायाम् अर्कन्सा नगरे बेण्टन्विल् क्षेत्रे स्थित श्रीरामानुजदास श्रीमन् वेणुगोपालमहोदयः भगवद्गीतायाः भाष्यं दत्तवान्। इदानीं तस्य भाष्यं संस्कृतभाषायां शृण्वन्तु। त्रयोदशोऽध्यायः क्षेत्रक्षेत्रज्ञविभागयोगः। 12तमः श्लोकः। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा अमृतम् अश्नुते अनादि मत्परं ब्रह्म न सत्तन्नासत् उच्यते। ओम। गीताचार्यः श्रीकृष्ण परमात्मा सार्जुनम् अस्मान् सर्वान् क्षेत्रक्षेत्रज्ञविभागयोगं शिक्षयति। परमात्मा वदति, अर्जुन, आत्मदर्शनं प्राप्तुम् आचरितव्यान् 20 गुणान् अहं तुभ्यम् उक्तवान्। इदानीम् अहं त्वाम् आत्मनः विषये वर्णयामि। आत्मा यत् शरीरे न भवति तस्य प्रकृतिं वर्णयामि। अर्जुन, यदि त्वम् अस्य आत्मनः माहात्म्यं जानासि तर्हि जननमरणचक्रात् मुक्तो भविष्यसि। अर्जुन, आत्मनः आदिः न भवति, आत्मनः जननं न भवति, आत्मा शुद्धस्वरूपी भवति। अर्जुन, आत्मा मत् परं भवति, अर्थात् अहम् आत्मनः ईश्वरो अस्मि। आत्मा ज्ञानस्वरूपी भवति। यथा दीपस्य प्रकाशः सर्वत्र सर्वव्यापी भवति, एवमेव आत्मनः ज्ञानं सर्वव्यापी भवति। परन्तु सृष्टेः अनन्तरम् आत्मा विविधानि शरीराणि प्राप्स्यति, यत्र अनेक नाम्ना सम्बोधितः भवति। अतः सत् इति ज्ञायते। परन्तु एतानि शरीराणि प्रलयकाले न भवन्ति, अतः असत् इति ज्ञायन्ते। परन्तु यदा आत्मा शरीरेषु सम्बन्धितः न भवति तदा आत्मा सत् असत् वा न उच्यते, तेषां परं भवति। अर्जुन, एवं श्रीकृष्ण परमात्मा अत्र आत्मनः माहात्म्यं वैभवं च वर्णयति। सः एव आत्मानं श्रेष्ठः देवः इत्यपि अत्र घोषयति। अतः श्रीमन्नारायणः एव अस्माकं परमात्मा इति वयं विश्वासं कुर्मः। अस्माकं जीवनं सार्थकं कर्तुं श्रीमन्नारायणे शरणागतिं कुर्वन्तः वयं सर्वे श्रीकृष्ण परमात्मनः वचनानि अनुसरामः। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा अमृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते। श्रीमद्भगवद्गीतायाः सारांशः, अष्टप्रतिज्ञाः च। श्रीकृष्णपरमात्मना भगवद्गीतायाः 18 अध्याये 65 श्लोकात् 70 श्लोकेषु 8 विषयाः गीतायाः सारांशरूपेण उक्ताः सन्ति। श्रीकृष्णः वदति, एतेषाम् 8 विषयाणाम् अनुसारिणः एव मम प्रियाः, अहं तान् सर्वथा रक्षिष्यामि इति। श्रीकृष्णपरमात्मनः सम्पूर्णां भगवद्गीतां श्रुत्वा अर्जुनः वदति यत्
करिष्ये वचनं तव इत्युक्ते हे कृष्ण भवान् यथा वदति तथैव करिष्यामि। अत एव श्रीकृष्णः सर्वविधसाफल्येन जयेन च अर्जुनम् अनुगृहीतवान् अस्ति। वयमपि एतान् अष्टविषयान् अनुसरेम इति प्रतिज्ञां कुर्मः। अस्य वचनस्य अपेक्षया अन्यपूजा तपः यज्ञः किमपि नास्ति एव। एताः अष्टप्रतिज्ञाः स्वमनसि हृदये च धारयन्तु। एतया प्रतिज्ञया श्रीकृष्णस्य प्रीतं मुखं वयं पश्येम। इदानीम् अस्माकम् अष्टप्रतिज्ञाः। भो श्रीमन्नारायण, यथा सूचितं भवता अहं सदा भवन्तं ध्यायामि। भो श्रीमन्नारायण, यथा उपदिष्टं भवता अहं सदा भक्तो भवामि। भो श्रीमन्नारायण, भवान् यावत् तृप्तिः भवेत् तावत् भवन्तं सेविष्ये। भो श्रीमन्नारायण, मम महती विश्वासः यत् अहं भवतः भक्तोऽस्मि। बद्धाञ्जलि भूत्वा भवन्तं सदा वन्दे। भो श्रीमन्नारायण, अहं भवतः वचनानि स्मरामि। मामेकं शरणं व्रज। भो श्रीमन्नारायण, भवतः चरणे एव आगतोऽस्मि। भो श्रीमन्नारायण, पुनः स्मरामि भवतः वचनं मा शुच। अहं कदापि न दुःखो भवामि। भो श्रीमन्नारायण, श्रीमद्भगवद्गीताम् अस्मभ्यं दत्त्वा अस्मान् सर्वान् अनुगृहीतवान् अस्ति। प्रतिदिनं भगवद्गीतायाः एकं श्लोकं वा शृणोमि उत वदामि इति प्रतिज्ञां करिष्ये। भो श्रीमन्नारायण, सर्वेभ्यः मानवेभ्यः भगवद्गीता भवता अनुगृहीता अस्ति। अज्ञातेभ्यः जनेभ्यः अपि एतां भगवद्गीतां नेतुं यतिष्ये। भो श्रीमन्नारायण, यथा भवता उक्तं तथा करिष्ये। यथा भवतः इच्छा तथैव आचरणं करिष्ये। भवतः एव सेवां करिष्ये। यदि एवं श्रीमन्नारायणस्य वचनं पालयेम तर्हि तदेव प्रत्येकस्य पूजा भविष्यति। पूर्णविश्वासेन पुनः प्रतिज्ञां कुर्मः। भो श्रीमन्नारायण, करिष्ये वचनं तव। ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा अमृतम् अश्नुते अनादि मत्परं ब्रह्म न सत्तन्नासत् उच्यते। ओम ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ञात्वा अमृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते।